श्रीललिताहृदयम् अथ श्रीललिताहृदयस्तोत्रं श्रीललिताम्बिकायै नमः। देवी उवाच देवदेव महादेव सच्चिदानन्दविग्रह सुधर्या हृदयं स्तोत्रं परं कौतूहलं विभो। ईश्वर उवाच साधु त्वया प्राज्ञे लोकानुग्रहकारकं रहस्यमपि वक्ष्यामि सावधानमनः शृणु। श्रीविद्यां जगतां दात्रीं सर्गस्थितिलयेश्वरीं नमामि ललितां नित्यां भक्तानामिष्टदायिनीं। विभुत्रिकोणसंयुक्तं वसुकोणसमन्वितं दशकोणद्वयोपेतं चतुर्दशसमन्वितं दलाष्टकेसरोपेतं दलषोडशकान्वितं वृत्तत्रयान्वितं भूमिसदनत्रयभूषितं नमामि ललिताचक्रं भक्तानामिष्टदायकम् अमृताम्बोनिधिं तत्र रत्नदीपं नमाम्यहं। नानावृक्षमहोद्यानं वन्देऽहं कल्पवाटिकां सन्तानवाटिकां वादे हरिचन्दनवाटिकां मन्दारवाटिकां पारिजातवाटीं मुदा भजे। नमामि तव देवेशी कदम्बवनवाटिकां पुष्यरागमहारत्नप्राकारं प्रणमाम्यहं। पद्मारागादिमणिभिः प्राकारं सर्वदा भजे। गोमेधरत्नप्राकारं वज्रप्राकारमाश्रये वैडूर्यारत्नप्राकारं प्रणमामि कुलेश्वरी। इन्द्रनीलाख्यरत्नानां प्राकारं प्रणमाम्यहं। मुक्ताफलमहारत्नप्राकारं प्रणमाम्यहं। मरताख्यमहारत्नप्राकाराय नमो नमः। विद्रुमाख्यमहारत्नप्राकारं प्रणमाम्यहं। माणिक्यमण्डपं रत्नसहस्रस्तभमण्डपं ललिते तव देवेशी भजाम्य अमृतवापिकाम् आनन्दवापिकां वन्दे विमर्शवापिकां भजे। भजे बालातपोल्गारं चन्द्रिकोगारिकां भजे। महाशत्रुङ्गारपरिकां महापद्माटवीं भजे। चिन्तामणिमहारत्नगृहराजं नमाम्यहं। पूर्वानायमयं पूर्वद्वारं देवि नमाम्यहं। दक्षिणाम्नाय रूपं ते दक्षिणद्वारमाश्रये नमामि पश्चिमद्वारं पश्चिमामान्यरूपकं वन्देऽहमुत्तरद्वारम् उत्तराम्नाय रूपकम् ऊर्ध्वान्मायमयं वन्दे ऊर्ध्वद्वारं कुलेश्वरी। ललिते तव देवेशी महासिंहासनं भजे। ब्रह्मात्मकं मञ्चपादमेकं तव नमाम्यहम्। एकं विष्णुमयं मञ्चपादमन्यं नमाम्यहम्। एकं रुद्रमयं मञ्चपादमन्यं नमाम्यहं। मञ्चपादं माप्येकं तव देवीश्वरात्मकं मञ्चैकफलकं वन्दे सदाशिवमयं शुभं। नमामि ते हसन्तूलतल्पकं परमेश्वरी। नमामि ते हंसतूलमहोपादानमुत्तमं कौस्तुभास्तरणं वन्दे तव नित्यं कुलेश्वरी। महावितानिकां वन्दे महायविनिकां भजे। एवं पूजागृहं ध्यात्वा श्रीचक्रे श्रीशिवां भजे। स्वदक्षिणे स्थापयामि भागे पुष्पाक्षतादिकान् अमितांस्ते महादेवी दीपान् सन्दर्शयाम्यहं। मूलेन त्रिपुराचक्रं तव सम्पूजयाम्यहं। त्रिभिखण्डैस्तवाक्यैः पूजयामि महेश्वरी। वायुवग्रिजलसंयुक्तं प्राणायामैरहं शिवे। शोषणां दाहनं चैव करोमि प्लावनं तथा। त्रिवारं मूलमन्त्रेण प्राणायामं करोम्यहं। पाषाण्डकारिणो भूता भूमायै चान्तरिक्षके करोम्यनेन मन्त्रेण तालत्रयमहं शिवे। नारायणोऽहं ब्रह्माहं भैरवोऽहं शिवोऽस्म्यहं। देवोऽहं परमानन्दोऽस्म्यहं त्रिपुरसुन्दरी। ध्यात्वा वै वज्रकवचं न्यासं तव करोम्यहं। कुमारी बीजसंयुक्तं महात्रिपुरसुन्दरी मां रक्ष रक्षेति यदि करोम्यज्ञलीमीश्वरी। महादेव्यासनायेति प्रकरोम्यासनं शिवे। चक्रासनं नमस्यामि सर्वमन्त्रासनं शिवे। साध्यसिद्धासनं मन्त्रैरेभिर्युक्तं महेश्वरी। करोम्यस्मिन् चक्र
मन्त्रैर्देवतासनमुत्तमं करोम्यत षण्डगाख्यं मातृकां च कलां न्यसे श्रीकण्ठकेशवं चैव प्रपञ्चं योगमातृकां तत्त्वन्यासं ततः कुर्वे चतुष्पीठं यथाचरे लघुषोडां ततः कुर्वे शक्तिन्यासं महोत्तमं पीठन्यासं ततः कुर्वे देवतावाहनं प्रिये कुङ्कुमान्यस कं चैव चक्रान्यासमाचरे चक्रन्यासं ततः कुर्वे न्यासं कामकलाद्वयं षोडशर्णमहामन्त्रे रङ्गन्यासं करोम्यहं महाषोडां ततः कुर्वे शाम्भवं च महाप्रिये ततो मूलं प्रजस्वात पादुकाञ्चं ततः परं गुरवे सम्यगर्च्यात देवतां यदि सम्भजे करोमि मण्डलं वृत्तं चतुरस्रं शिवप्रिये पुष्पैरभ्यर्चसाधारं शङ्खं सम्पूजयामहम् अर्चयामि षण्डकेन जलमापूरयाम्यहं ददामि चादिमं बिन्दुं कुर्वे मूलाविमन्त्रितं लज्जलेन जगन्मातस्त्रिकोणं वृत्तसंयुतं शल्कोणं चतुरस्रं च मण्डलं प्रणमाम्यहं विद्यया पूजयामिह शिखण्डेन तु पूजनं बीजेन वृत्तशल्कोणं पूजयामि तव प्रिये तस्मिन् देवी कलात्मानां मणिमण्डलमाश्रये दूर्मां नमस्यामि ऊष्मां च ज्वलनीं तथा ज्वालिनीं च नमस्यामि वन्देऽहं विस्फुलिङ्गिनीं सुश्रियं च सुरूपां च कम्पिलां प्रणमाम्यहं नौमि हव्यवहां नित्यां भजे कव्यवहां कलां सूर्याग्रिमण्डलां तत्र सकला द्वादशात्मकम् अर्धपाद्यमहं तन्त्र तपिनीं तापिनीं भजे धूम्रां मरीचिं वन्देऽहं ज्वालिनीं मरुहं भजे सुषुम्नां भोगदां वन्दे भजे विश्वां च बोधिनीं धारिणीं च क्षमां वन्दे सौरीर्येतः कला भजे आश्रये मन्मलं चान्द्रं तल्लकला षोडशात्मकम् अमृतां मानदां वन्दे पूषां तृष्टिं भजाम्यहं पृष्टिं भजे महादेवी भजेऽहं च रतिं धृतं रशनीं चन्द्रिकां वन्दे कान्तिं ज्योत्सनाश्रियं भजे ने औमि प्रीतिं चागत दाञ्च पूर्णिमामृतां भजे त्रिकोणलेखनं कुर्वे आकारादि सुरेखकं हलक्षवर्णसंयुक्तं स्फीतं च हंसभास्करम् वाक्कामशक्तिसंयुक्तं हंसमाराधयाम्यहं वृत्तादन्निषडस्रस्यै लेखनं प्रकरोम्यहं पुरतोग्र्यादिशल्क ओणं खगगेनार्चयाम्यहं श्रीविद्यया सप्तवारं करोम्यत्राभिमन्त्रितं समर्पयामि देवेशी तस्मात् गन्धाक्षतादिकं ध्यायामि पूजाद्रव्येषु तत्सर्वं विद्ययायुतं चतुर्नवतिसन्मन्त्रान् स्पृष्ट्वा तत्प्रजपाम्यहं वह्नेश कला सूर्यकला द्वादशकं भजे आश्रये षोडशकलास्तत्र चन्द्रमसस्तदा सृष्टिं वृद्धिं स्मृतिं वन्दे मेधां कान्तिं तथैव च लक्ष्मीं द्युतिं स्थितां वन्दे स्थितिं सिद्धिं भजाम्यहम् एता ब्रह्मकलां वन्दे जरान्तां पालिनीं भजे शान्तिं नमामीश्वरीं च रतिं वन्दे च कारिकां वरदाह्यादिनीं वन्दे प्रीतिं दीर्घां भजाम्यहम् एता विष्णु अकलां वन्दे तीक्ष्णां रौद्रीं भयां भजे निद्रा तन्द्रीं क्षुधां वन्दे नमामि क्रोधिनीं क्रियाम् उल्कारे मृत्युरूपां च एता रुद्रकला भजे नीलां पीतां भजे श्वेतां वन्देऽहमरुणां कलाम् अनन्तक्यां कलां चेति ईश्वरस्य कला भजे निवृत्तिं च प्रतिष्ठां च विद्यां शान्ति भजाम्यहं रोदिकां दीपिकां वन्दे रेचिकां मोचिकां भजे परां सूक्ष्मां मृतां सूक्ष्मां प्रणामि कुलेश्वरी ज्ञानाख्याञ्च नमस्यामि नौमि ज्ञानामृतां कलाम् आप्यायिनी व्यापिनीं च मोदिनीं प्रणमाम्यहं कलाः सदाशिवस्येताः षोडश प्रणमाम्यहं विष्णुयोनि नमस्यामि मूलविद्यां नमाम्यहं त्र्यम्बकं नमस्यामि त्वद्विष्णुं प्रणमाम्यहं विष्णुयोनिं नमस्यामि मूलविद्यां नमाम्यहम् अमृतं
मंत्रिदं वन्दे चतुर्नवतिभिस्तदा अखण्डैकरसानन्द करे परसुधात्मनि स्वच्छन्द स्वपुरणं मन्त्रं निदेहि कुलरूपिणि अकुलस्थामृताकारे सिद्धिज्ञानकरे परे अमृतन्निदेह्यस्मिन् वस्तु निक्लिन्नरूपिणि तद्रूपानेकरस्य त्वं कृत्वा ह्येतत्स्वरूपिणि भूत्वा परमामृताकारमयि चित् स्फुरणं कुरु ये भिन्ननुत्तमेर्वन्दे मन्त्रितं परमामृतं ज्योतिर्मयमिदं वन्दे परमर्द्यं च सुन्दरी तद्विन्दुभिर्मे शिरसि गुरुं सन्तर्पयाम्यहं ब्रह्मास्मिन् तद्विदुं कुण्डलिन्यां जुहोम्यहं हच्चहृस्तां महादेवीं महात्रिपुरसुन्दरीं निरस्तमोहतिमिरां साक्षात् संवित्स्वरूपिणीं नासापुटात् परकला मतनिर्गमयाम्यहं नमामि योनिमध्यास्तां त्रिकण्डकुसुमाञ्जलिं जगन्मातर्महादेवी यन्त्रे त्वां स्थापयाम्यहं सुधाचैतन्यमूर्तिं ते कल्पयामि मनुं तव अनेन देवमन्त्रयं त्रेत्वा स्थापयाम्यहं महापद्मवनान्तस्ते कारणानन्तविग्रहे सर्वभूतहिते मातरे ह्यपि परमेश्वरी देवेशी भक्तसुलभे सर्वाभरणभूषिते यावत् त्वं पूजयामिह तावत् त्वं सुस्थिरा भव। अनेन मन्त्रयुग्मेन त्वामत्रावाहयाम्यहं कल्पयामि नमः पादमर्ध्यं ते कल्पयाम्यहं गन्धतैलाभ्यं जनं च मज्जचालाप्रवेशं कल्पयामि नमस्तस्मै मणिपीठोप्रवेशनं दिव्यस्राणि यमीशानि गृहाणोद्वर्तनं शुभे गृहाणोष्णानादकस्नानं कल्पयामि न्याभिषेचनं हेमकुम्भायुतैः स्निग्धैः कल्पयाम्यभिषेचनं कल्पयामि नमस्तुभ्यं दे औतेन परिमार्जनं बालभानुप्रतीकाशं दुकूलं परिधानकम् अरुणेन दुकुलेनोत्तरीयं कल्पयाम्यहं प्रवेशनं कल्पयामि सर्वाङ्गानि विलेपनं नमस्ते कल्पयाम्यत्र मणिपीठोपवेशनम् अष्टगन्धेः कल्पयामि तव लेखनमम्बिके कालागरुमहाधूपं कल्पयामि नमः शिवे मल्लिकामाला तीजाति चम्पकादिमनोरमैः अर्चितां कुसुमैर्मालां कल्पयामि नमः शिवे प्रवेशनं कल्पयामि नमो भूषणमण्डपे उपवेश्वं रत्नपीठे तत्र ते कल्पयाम्यहं नवमाणिक्यमकुटं तत्र ते कल्पयाम्यहं शरच्चन्द्रनिर्भं युक्तं तच्च द्रशकुलं कलं तव ततसीमन्तसिन्दूरं कस्तूरीतिलकं तव कालज्ञानं कल्पयामि पालियुगलमुत्तमं मणिकुण्डलयुग्मं च नासाभरणमीश्वरी ताटङ्कयुगलं देवी ललिते धारयाम्यहम् अताद्याम्भूषणं कण्ठे महाचिन्ताकमुत्तमं पदकन्ते कल्पयामि महापादकमुत्तमं मुक्तावलीं कल्पयामि चैकावली समन्वितां चन्नवीरं च केयूरयुगलानां चतुष्टयं वलयावलिमालानां चेर्मिकावलिमीश्वरी काञ्चीधामकटीसूत्र सौभाग्यभरणं च ते त्रिपुरे पादकटकं कल्पये रत्ननूपुरं पादाङ्गुलीयकन्तुभ्यं पाशमेकं करे तव अन्ये करे कुशं देवी पूण्ड्रेक्षुदनुषं तव अपरे पुष्पबाणं च श्रीमन्माणिक्यपादुके तदावरणदेवेशि महामञ्चाधिरोहणं कामेश्वराङ्कपर्यङ्क उपमेशनमुत्तमं सुदया पूर्णचषकं ततस्तत्पानमुत्तमं कर्पूरवीटिकां तुभ्यं कल्पयामि नमः शिवे आनन्दोल्लासविलसद्धंसं ते कल्पयाम्यहं मङ्गलारात्रिकं वदे छत्रं ते कल्पयाम्यहं चामरं युगलं देवीदर्पणं कल्पयाम्यहं तालविंत्रं कल्पयामि गन्धपुष्पाक्ष तैरपि धूपं दीपश्च नैवेद्यं कल्पयामि शिवप्रिये अताहं वैन्दवे चक्रे सर्वानन्दमयात्मके रत्नसिंहासने रम्ये समासीनां शिवप्रियाम् उद्यद्भानुसहस्रां भाजपुष्पां च समप्रभां नवरत्नप्रभायुक्तमकुटेन विराजितां चन्द्ररेखा समोपेतां कस्तूरी तिलकाङ्कितां
कामकोदण्डसौन्दर्य निर्जितभ्रूलतायुताम् अञ्जनाचित्तनेत्रां तु पद्मपत्रनिवेशनाम् मणिकुण्डलसंयुक्त कर्णद्वयविराजितां ताम्बूलपरितमुखीं सुस्मितांस्य विराजिताम् आद्यभूषणसंयुक्तां हेमचिन्ताकसंयुतां पदकेन समोपेतां महापदकसंयुतां मुक्ताफलसमोपेता मेकामलिसमन्वितां कौसुभाङ्गदसंयुक्त चतुर्बाहुसमन्विताम् अष्टङ्गदसमोपेतां श्रीचन्दनविराजितां हेमकुम्भोपमप्रख्यस्तनन्दध्वविराजितां रत्नवस्त्रपरिधानां रत्नकञ्चुकसंयुतां सूक्ष्मारोमावलियुक्त तनुमध्वविराजितां मुक्तामणिख्याखचित काञ्चीयुतनितम्बनीं सदाशिवाङ्ककस्त बृहन्महाजगन्मण्डलां कदलीस्तम्भं बसरां जूदरुद्धयविराजितां कपाले कान्तिसंकाश जङ्घायुगलशोभितां गूढगुल्फद्वयोपेतां रक्तपादसमन्वितां ब्रह्माविष्णुमहेशादिकिरीट सूर्जिताङ्घ्रिकां कान्त्या विराजितपदां भक्तत्राणपरायणां ईक्षुकार्मुकपुष्पेषु पाशाङ्कुशधरां शुभां संवित्स्वरूपिणीं वन्दे ध्यायामि परमेश्वरी प्रदर्श्याम्यसि वेदसामुद्राः फलप्रदाः त्वां तर्पयामि त्रिपुरे त्रिदना पार्वती अग्रो महेशा दिग्भागे नैऋत्यां मारुते तथा इन्द्रां शावारुणी भागे षण्डगान्यर्चये क्रमात् आद्यां कामेश्वरी वन्दे नमामि भगमालिनीं नित्याक्लीन्नां नमस्यामि बेरुण्डां प्रणमाम्यहं वह्निवासां नमस्यामि महाविद्येश्वरी भजे शिवदूतीं नमस्यामि त्वरितां कुलसुन्दरीं नित्यां नीलपताकां च विजयां सर्वमङ्गलां ज्वालामालां च चित्रां च महानित्यां च संस्तुवे प्रकाशानन्दनाथाख्यां पराशक्ति नमाम्यहं शुक्लदेवीं नमस्यामि प्रणमामि कुलेश्वरीं परिशिवानन्दनाथाख्यां पराशक्ति नमाम्यहम् कौलेश्वरानन्दनाथं नौमि कामेश्वरीं सदा भोगानन्दनमस्यामि सिद्धोगं च वरानने क्लिन्नानन्दं नमस्यामि समयानन्दमेव च सहजानं नन्दनाथं च प्रणमामि मुहुर्मुहुः मानवौघं नमस्यामि गगनानन्दगम्प्यहं विश्वानन्दं नमस्यामि विमलानन्दमेव च मदनानन्दनाथं च भुवनानन्दरूपिणी लीलानन्द नमस्यामि स्वात्मानन्दं महेश्वरी प्रणमामि प्रियानन्दं सर्वकामफलप्रदां परमेष्टिगुरुं वन्दे परमं गुरुमाश्रये श्रीगुरुं प्रणमस्यामि मूर्तिर्महा ब्रह्माभिलेश्वरीं श्रीमदानन्दानाथाख्य श्रीगुरोपादुकां तथा अथ प्राथमिके देवी चतुरश्रे कुलेश्वरी अनिमालं किमां वन्दे महिमां प्रणमाम्यहम् ईशित्वा सिद्धिं कलये वशित्वं प्रणमाम्यहं प्राज्ञाम्यसिद्धिं भुक्तिं च इच्छाप्राप्तिम् अहं भजे सर्वकामसिद्धिमहं भजे मध्य मे चतुरः श्रेयं ब्राह्मी महेश्वरं भजे कौमारीं वैष्णवीं वन्दे वाराहीं प्रणमाम्यहं माहेन्द्रीमपि चामुण्डां महालक्ष्मीं महें भजे तृतीये चतुर्षे तु सर्वसंक्षोभिनीं भजे सर्वविद्रापिणीं मुद्रां सर्वाकर्षिणिकां भजे मुद्रां वंशकरीं वन्दे सर्वोन्मादिनिकां भजे महांकुशां मुद्रां केचरीं प्रणमाम्यहं बीजामुद्रां योनिमुद्रां भजे सर्वत्रिकण्डिनीं त्रैलोक्यमोहनं चक्रं नमामि ललिते तव नमामि योगिनीं तत्र प्रकटाख्यामभीष्टदां सुधार्णवासनं वन्दे तत्र ते परमेश्वरी चक्रेश्वरीमहं वन्दे त्रिपुरां प्रणमाम्यहं सर्वसंक्षोभिनीं मुद्रा ततोऽहं कलये शिवे अतां षोडशदले कामाकर्षिणिकां भजे
बुद्धाकर्षिणिकां वन्दे हङ्काराकर्षिणीं भजे शब्दाकर्षिणिकां वन्दे स्पर्शाकर्षिणिकां भजे रूपाकर्षिणीं का वन्दे रमाकर्षिणिकां भजे गन्धाकर्षिणिकां वन्दे चित्ताकर्षिणिकां भजे धैर्याकर्षिणिकां वन्दे स्मृत्याकर्षिणिकां भजे नामाकर्षिणिकां वन्दे बीजाकर्षिणिकां भजे आत्माकर्षिणिकां वन्दे अमृताकर्षिणिकां भजे शरीराकर्षिणिकां वन्दे नित्यां श्रीपरमेश्वरी सर्वाशापूरकं वन्दे कल्पयेऽहं तवेश्वरी गुप्ताख्यां योगिनीं वन्दे मातरं गुप्तपूज्यतां पोताम्बुजासनं तत्र नमामि ललिते तव त्रिपुरेशीं नमस्यामि भजामिष्टार्थसिद्धिदां सर्वाविद्राविनीं मुद्रां तत्राहं ते विचन्तये शिवे तवाष्टपुत्रे पत्रे हमनङ्गकुसुमां भजे अनङ्गमेखलां वन्दे अनङ्गमदनां भजे नमोऽहं प्रणश्यामि अनङ्गमदनातुराम् अनङ्गरेखां कलये भजे नङ्गां च वेगिनीम् अनङ्गाकुशवन्दे हमनङ्गमालिनीं भजे तत्राहं प्रणश्यामि देव्या आसनमुत्तमं नमामि जगतीशानां तत्त्रिपुरसुन्दरीं सर्वकर्षिणिकां मुद्रां तत्राह कल्पयामि ते भुवनाश्रये तव शिवे सर्वसंक्षोभिनीं भजे सर्वविद्राविनीं वन्दे सर्वकर्षिणिकां भजे सर्वह्यादिनीं वन्दे सर्वसम्मोहिनीं भजे सकलस्तम्भिनीं वन्दे कलये सर्वजृम्भिणीं वशंकरे नमस्यामि सर्वरज्ञिनिकां भजे सकलोन्मदिनीं भजे सवार्थसाधके सम्पत्तिपुरिकां वन्दे सर्वमन्त्रमयीं भजे भजाम्येव ततशक्तिं सर्वद्वन्द्वक्षरं करीं तत्राहं कलये चक्रं सर्वसौभाग्यदायकं नमामि जगतां दात्रीं सम्प्रदायाख्ययोगिनं नमामि परमेशनीं महात्रिपुरवासिनं कलयेऽहं तव शिवे मुद्रां सर्वशङ्करीं बहिर्दृशारे ते देवी सर्वसिद्धिप्रदां भजे सर्वसम्पत्प्रदां वन्दे सर्वप्रियङ्करीं भजे नमाम्यहं ततो देवीं सर्वमङ्गलकारिणीं सर्वकामप्रदां वन्दे सर्वदुःखविमोचिनम् सर्वमृत्युप्रशमनीं सर्वविघ्ननिवारिणीं सर्वाङ्गसुन्दरीं वन्दे सर्वसौभाग्यदायिनीं सर्वार्थसाधकं चक्रं तत्राहं विचिन्तये तत्राहं ते नमस्यामि कुलोत्तीर्णाख्ययोगिनीं सर्वमन्त्रसनं वन्दे त्रिपुराश्रियमाश्रये कलयामि ततो मुद्रां सर्वोन्मादनकारिणीं अन्तर्दृशारे ते देवी सर्वज्ञां प्रणमाम्यहं सर्वशक्ति नमस्यामि सर्वैश्वर्यप्रदां भजे सर्वज्ञानमयीं वन्दे सर्वव्याधिविनाशिनीं सर्वाधारस्वरूपां च सर्वपापहरां भजे सर्वानन्दमयीं देवी सर्वरक्षास्वरूपिणीं प्रणमामि महादेवी सर्वेत्सितफलप्रदां सर्वरक्षाकरं चक्रं सुन्दरीं कलये सदा निगर्भयोर्नीं वन्दे तत्राहं प्रणमाम्यहं साध्यसिद्धासनं वन्दे भजे त्रिपुरमालिनीं कलयामि ततो देवीं मुद्रां सर्वमहाङ्कुशाम् अष्टारे वशिनीं वन्दे महाकामेश्वरीं भजे मोदिनीं विमलां वन्दे अरुणाजयिनीं भजे सर्वेश्वरीं नमस्यामि कौलिनीं प्रणमाम्यहं सर्वरोगहरं चक्रं तत्राहं कलये सदा नमामि त्रिपुरासिद्धिं भजे मुद्रां च केचरीं महात्रिकोणवत् बाहुचतुरस्रे कुलेश्वरी नमामि जुम्बणाभानं सर्वसम्मोहिनीं भजे पाशं चापं भजे नित्यं भजे स्तम्भनमङ्कुशं त्रिकोणमहं जगद्धात्रीं महाकामेश्वरीं भजे महावज्रेश्वरीं वन्दे महाश्रीभगमालिनीं महाश्रीं सुन्दरीं वन्दे सर्वकामफलप्रदां सर्वसिद्धिप्रदं चक्रं तव देवी नमाम्यहं नमाम्यते रहस्याङ्ख्ययोगिनीं तव कामदां त्रिपुराम्बां नमस्यामि बीजामुद्रां महां भजे मूलमन्त्रेण ललिते
तल्बन्धो पूजयाम्यहं सर्वानन्दमयं चक्रं तव देवी भजाम्यहं परां रहस्यांख्यां योगिनीं तत्र कामदां महाचक्रेश्वरीं वन्दे योनिमुद्रामहं भजे धूपदीपादिकं सर्वमर्पितं कल्पयाम्यहं त्वल्पीतये महामुद्रां दर्शयामि ततः शिवे शाल्यन्नं मधुसंयुक्तं पायसापूपसंयुक्तं धृतसूपसमायुक्तं दधिक्षीरसमन्वितं सर्वभक्षसमायुक्तं बहुशाकसमन्वितं निक्षिप्य काञ्चने पात्रे नैवेद्यं कल्पयामि ते संकल्पबिन्दुना चक्रं कुचौ विद्युतयेन च योनिश्वसपराद्वेन कृत्वा श्रीललिते तव एतत् कामकलारूपं भक्तानां सर्वकामदं सर्वसौभाग्यदं वन्दे तत्र त्रिपुरसुन्दरीं वामभागे महेशानि वृत्तं चतुरस्रकं कृत्वा गन्धाक्षताद्यै चार्चर्यामि महेश्वरीं वाग्दवादं नमस्यामि तत्र व्यापकमण्डलं जलयुक्तेन पानो च शुद्धमुद्रा समन्वितां तत्र मन्त्रेण दास्यामि देवी ते बलिमुत्तमं नमस्ते देवदेवेशि नमः त्रैलोक्यवन्दिते नमः शिववराङ्कस्ते नमः श्रीपुरसुन्दरी प्रदक्षिणनमस्कारमनेनाहं करोमि ते ततः सङ्कल्पमन्त्राणां समाजं परमेश्वरी प्रजपामि महाविद्यां त्वत् प्रीत्यर्थमहं शिवे तव विद्यां प्रचद्वात नौमि त्वां परमेश्वरी महादेवी महेशानि महाशिवमये प्रिये महानित्ये महासिद्धे त्वामहं शरणं शिवे जयत्वन्त्रिपुरे देवी ललिते परमेश्वरी सदाशिवप्रियं करी पाहि मां करुणानिधे जगन्मातर्जगद्रूपे जगदीश्वरवल्लभे जगन्मयी जगत्स्तुल्ये गौरी त्वामहमाश्रये आनाद्ये सर्वलोकानामाद्ये भक्तेष्टदायिने गिरिराजेन्द्रतनये नमस्ते त्रिपुरसुन्दरी जयारीं जय देवीश ब्रह्ममातर्महेश्वरी विष्णुमातारमाद्यं ते हरमातसुरेश्वरी ब्रह्म्यादादिमातृसंस्तुल्ये सर्वाभरणसंयुक्ते ज्योतिर्मयी महारूपे पाहि मां त्रिपुरे सदा लक्ष्मीवाण्यादिसम्पूज्ये ब्रह्म विष्णुशिवप्रिया भजामि तव पादाग्यं देवी त्रिपुरसुन्दरी त्वल्प्रीत्यर्थयतः काञ्चीशक्ति वे पूजयाम्यहं ततश्च केतनां शक्ति तर्पयामि महेश्वरी तथापि त्वां भजं स्तोषं चिदग्रो च ददाम्यहं तल्प्रीत्यर्थं महादेवी ममाभीष्टार्थसिद्धये बुद्धा त्वां केचरी मुद्रां क्षमास्वोद्वासयाम्यहं तिष्ठ मे हृदये नित्यं त्रिपुरे परमेश्वरी जगदम्ब महाराज्ञी महाशक्ति शिवप्रिये ह्यचक्रे तिष्ठ मे नित्यं महात्रिपुरसुन्दरी एतत् त्रिपुरसुन्दर्या हृदयं सर्वकामदां महारहस्यं सततं दुर्लभं दैवतैरपि साक्षात् सदाशिवेनोक्तं गुह्याद्गुह्यमनुत्तमं यः पते श्रद्धया नित्यं शत्रुऋणयाद्वा समाहितः नित्यपूजाफलं देव्या स्थलभेन्नात्र संशयः पापैः समुच्यते सद्यः कायवाक् सिद्धसम्भवैः पूर्वजन्म ब्रदतैज्ञानाज्ञकृतैरपि सर्वऋतुषु यत् पुण्यं सर्वतीर्थेषु यत्फलं तत्पुण्यं लभते नित्यं मानवो नात्र संशयः अचलां लभते लक्ष्मीं त्रैलोक्यनातिदुर्लभं साक्षात् विष्णुर्महालक्ष्मी या शीघ्रमेव भविष्यति अष्टैश्वर्यम् आप्नोति स शीघ्रं मानवोत्तमः दण्डिका पादुका सिद्ध्यादिष्टकं शीघ्रमश्नुते श्रीमन्त्रिपुराम्बिकायै नमः श्रीललिता हृदयस्तोत्रं सम्पूर्णम्।